Chapter 4, Sloka 29. अपाने जुह्वति प्राणम्, अपाने जुह्वति प्राणम्, अपाने जुह्वति प्राणम्, प्राणे पानन्ततापरे, प्राणे पानन्ततापरे, प्राणे पानन्ततापरे, अपाने जुह्वति प्राणम्, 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 प्राणे पानन्ततापरे, प्राणापानगतिरुद्ध्वा, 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 प्राणायामपरायणाः, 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 प्राणापानगतिरुद्ध्वा, प्राणायामपरायणाः, प्राणापानगतिरुद्ध्वा, प्राणायामपरायणाः, प्राणापानगतिरुद्ध्वा, प्राणायामपरायणाः, प्राणापानगतिरुद्ध्वा, प्राणायामपरायणाः, प्राणापानगतिरुद्ध्वा, प्राणायामपरायणाः, अपाने जुह्वति प्राणम्, प्राणे पानन्ततापरे, प्राणापानगतिरुद्ध्वा, प्राणायामपरायणाः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.